कर्पूरनीराजनं दर्शयेत्। अघोरेभ्यो घोरेभ्यो घोरघोरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते रुद्ररूपेभ्यः। श्रीमन्महागणाधिपतये आनन्दमङ्गलकर्पूरनीराजनं दर्शयामि। नीराजनानन्दरे विद्ध आचमनीयं समर्पयामि नमस्करोमि। यमलोकजानन महाराज की जय। सुमुखश्चैकदन्तश्च विकलो गजकर्णकः शम्भोधरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुरणाध्यक्षपालचन्द्रो गजाननः शोर्पकर्णो हेरम्बस्कन्दपूर्वजः यपडे तृणयादवी विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सर्वकार्येषु विघ्नस्तस्य न जायते एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीमन्महागणाधिपतये नमः। वेदोक्तदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। पुनः पूजनं च करिष्ये। रामराभ्यां बीजयामि वीरं श्रावयामि स्नानारोहयामि समस्तराजोपचार देवोपचार भक्तोपचार मन्त्रोपचार पूजां समर्पयामि। वन्दे नमच्युतं पूजितं मया देव परिपूर्णं ततस्तदे अनजाध्यानावाहनादि षोडशोपचार पूजनेन भगवान् सर्वात्मकः सर्वं श्रीगजानन शरणारविन्दार्पणमस्तु। श्रीमन्महागणाधिपतये नमः। श्रीमन्महागणाधिपति अनुग्रह कटाक्ष प्रसादं शिरसा गृह्णाति। शतमानं भवति शतायः पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। श्रीमन्महागणाधिपति देवतानुग्रह कटाक्ष प्रसाद सिद्धिरस्तु। ओम यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं यत्र पूर्वे साध्याः सन्ति देवाः। श्रीमन्महागणाधिपतये नमः। यथास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। ततः आदित्याय नवग्रह देवताभ्यो नमः। ओम आदित्यमे सामर्थ्यमानोडि वेदनोर्तमत्तिंज यज्ञेनोदारदेन देवोयाय घोरावशिष्टनामन्दोदमृणेमहे अवतारमश्वेदमस्येत्य सुगुणं रुद्राय प्रचेतसे मेष्टमाण दव्यसे वोचेमचन्दमगोणदे अधिदेवता प्रत्युदेवता सहितामग्ने सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। नमस्कारं जी। सूर्याय नमः। सूर्यग्रहमावाहयामि स्थापयामि पूजयामि। ओम आप्याजस्य राजे विश्वतः सोमवृष्टियं भवाजस्य संगते अप्सुमे सोमो अब्रवीदन्तर विश्वानि भेषजाग्निञ्च विश्वजम्भोमावश्य विश्ववेशजीः गौरीमाय सलिलानि दक्षते गौरीपयसाजसुष्टी अष्टावधी नवपदी बहुवशी सहस्राक्षरा परमेद्योमन्न अधिदेवता प्रतिदेवता सहिता सूर्यग्रहस्य आग्नेयदिग्भागे चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि। अस्य चन्द्रग्रह देवता अत्यन्तानुकूल्यता फलसिद्धिरस्तु। ओम अग्निरमोहाराय पद्मदिव्याजम् अपामो रेतागो सरिन्वति स्योनापतिविभवा नक्षरानिवेशनी यच्छानश्चरमसप्रदाः क्षेत्रस्य उदनावयगो धेने वजयावसि गामश्वं भोजिपादरोमृडादिदृशे अधिदेवता प्रत्यधिदेवता सहिता सूर्यग्रहस्य दक्षिणदिग्भागे अंगारकग्रहमावाहयामि स्थापयामि पूजयामि। अस्य अंगारकग्रहदेवता अत्यन्त अनुकूल्यता फलसिद्धिरस्तु। ओम पूज्यस्वाग्ने प्रतिजागृष्येन मिष्टाभूते सुखं सुचेतामजञ्च पुनः कृण्वगुस्वादरण्यवानन्वाजागं सीत्वैदं सुवेदं नर्विचक्रमे तेदानि तदेवता समूढमस्य वागं सुरे सहस्रशीरुषा पुरुषः सहस्राख्य सहस्रपादं विश्वतो वृत्वा विष्णुदशाङ्गुलं देवता प्रत्यधिदेवता सहिता सूर्यग्रहस्य ईशान्यदिग्भागे बुधग्रहमावाहयामि स्थापयामि पूजयामि। श्रीरमाणस्य बुधग्रहदेवता अत्यन्तानुकूल्यता फलसिद्धिरस्तु। ओम बृहस्पते अधियदर्यो अरुहाद्यमद्विवादिकृतमज्जनेषु यद्दीरयच्छपदरथ प्रजातत तस्माद्द्रविणन्धे चित्रं प्रवहजज्ञानं प्रथमं पुरस्ताद्विधीयपदसृजोवेनावः निजा उपमा अस्य विष्टा सदश्च योनिमसदश्च विवः विश्वतस्परि हवामहे जनेभ्यः आगमस्तु केवलादिदेवता प्रत्यधिदेवता सहिता सूर्यग्रहस्य उत्तरदिग्भागे बृहस्पति
बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि अस्य यजमानस्य बृहस्पतिग्रहदेवता अत्यन्तनुकूल्यता फलसिद्धिरस्तु ओम शुक्रन्ते अन्यद्यजन्ते रूपे हनि जौरिवासी विश्वाहिवायावधीश्वदाव भद्राने भूषण्यः राजरस्तु इंद्राणी मासुरारि शोचपत्ते महमश्रवम् यस्यापरञ्जनजलधामृतेवतिः परद्वयवाहि सोमं यथाचार्यादे अभिवस्तुतस्य नीलवदोरजर्मन्नाय वासन्तु कवयस्तु जग्नाः देवता प्रत्यदेवता सहिता सूर्यग्रहस्य प्राग्दिग्भागे शुक्रग्रहमावाहयामि स्थापयामि पूजयामि अस्य यजमानस्य शुक्रग्रहदेवता अत्यन्त अनुकूल्यता फलसिद्धिरस्तु तथास्तु ओम शमग्निरक्षरस्कलच्छन्नस्तवतु सूर्यः संवातो वात्परवा अवस्थितः आयुधोमगं सर्वजवाय जोधा हरिः यवगं हयज्ञागत्यग्नितो दोरङ्कृतः देरत्वदेतान्यो विश्वाजातानि परितापभूव कामास्ते जोमस्तन्नस्तवयग्दुष्यामुदयोरेण प्रत्यदेवता सहिता सूर्यग्रहस्य पश्चिमदिग्भागे शनैश्चरग्रहमावाहयामि स्थापयामि पूजयामि अस्य यजमानस्य शनैश्चरग्रहदेवता अत्यन्तनुकूल्यता फलसिद्धिरस्तु ओम अजानचित्र आभुगदो देशदाविदत्सकाः कयाशिचिष्टयायता आजङ्गो कृष्णेरक्रमेण सनन्मातरं पुरः विदरञ्च प्रयं शुभः सर्पेभ्यो येके च पृथिवीमनो ये अन्तरिक्षे दिव्येभ्यः सर्पेभ्यो नमः देवता प्रत्यदेवता सहिता सूर्यग्रहस्य निरृतदिग्भागे राहुग्रहमावाहयामि स्थापयामि पूजयामि अस्य यजमानस्य राहुग्रहदेवता अत्यन्तानुकूल्यता फलसिद्धिरस्तु ओम केतुं कृण्वन्नवेशो मर्यापेक्षते समसिद्धिरजायथा चित्रं चलिन्दमस्मै चित्रक्षेत्रचित्रदमं वयोधा गयं पुरवेदं रहन्तं चन्द्रचन्द्राभिर्गणदेयवस्वा देवानां पदवेः कवीनां भृतिविप्राणां महियोर्गानां रुद्रानागस्वधिर्वणानागो सोमः पवित्रमत्येते वन्नो अधिदेवता प्रत्यधिदेवता सहिता सूर्यग्रहस्य वायव्यदिग्भागे